श्री सरस्वती अष्टोत्तर शतनाम स्तोत्रम्। सरस्वती महाभद्रा महामाया वरप्रदा श्रीपदा पद्मनिलया पद्माक्षी पद्मवक्त्रगा शिवानुजा पुस्तकभृत ज्ञानमुद्रा रमापरा कामरूपा महाविद्या महापातकनाशिनी महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवंदिता महाकाली महापासा महाकारा महांगुसा पिता च विमला विश्वा विद्युन्माला च वैष्णवी चंद्रिका चंद्रवदना चंदलेखा विभूषिता सावित्री सुरसा देवी दिव्यालंकारभूषिता वाग्देवी वसुधा तीव्रा महाभद्रा महाबला भोगदा भारती भामा गोविंदा गोमती शिवा जटिला विंध्यवासा च विंध्याचल विराजिता चंडिका वैष्णवी ब्राह्मी ब्रह्मजानैक साधना सौदामिनी सुधामूर्ति सुब्रदा सुरपूजिता सुवासिनी सुनासा च विनिद्रा पद्मलोचना विद्यारूपा विशालाक्षी ब्रह्मजाया महाफला त्रयमूर्ति त्रिकालज्ञा त्रिगुणा शस्त्ररूपिणी शुम्भासुरप्रमथिनी शुभ्रदा च स्वरात्मिका रक्तबीजनिहन्त्री च चामुण्डा चाम्बिका तथा मुण्डकाय प्रहरणा धूम्रलोचनमर्दना सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता कालरात्रि कलाधारा रूपसौभाग्यदायिनी वाग्देवी च वरारोहा वाराही वारिजासना चित्रांबरा चित्रगंधा चित्रमाल्य विभूषिता कांता कामप्रदा वंध्या विद्याधर सुपूजिता श्वेतासना नीलभुजा चतुर्वर्ग फलप्रदा चतुरानन साम्राज्या रक्तमंध्या निरंजना हंसासना नीलजंघा ब्रह्म विष्णु शिवात्मिका एवं सरस्वती देव्या नाम्नामष्टोत्तरं शतम्। सरस्वती महाभद्रा महामाया वरप्रदा श्रीपदा पद्मनिलया पद्माक्षी पद्मवक्त्रगा शिवानुजा पुस्तकभृत ज्ञानमुद्रा रमापरा कामरूपा महाविद्या महापातकनाशिनी महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवंदिता महाकाली महापासा महाकारा महांगुसा पिता च विमला विश्वा विद्युन्माला च वैष्णवी चंद्रिका चंद्रवदना चंदलेखा विभूषिता सावित्री सुरसा देवी दिव्यालंकारभूषिता वाग्देवी वसुधा तीव्रा महाभद्रा महाबला भोगदा भारती भामा गोविंदा गोमती शिवा जटिला विंध्यवासा च विंध्याचल विराजिता चंडिका वैष्णवी ब्राह्मी ब्रह्मजानैक साधना सौदामिनी सुधामूर्ति सुब्रदा सुरपूजिता सुवासिनी सुनासा च विनिद्रा पद्मलोचना विद्यारूपा विशालाक्षी ब्रह्मजाया महाफला त्रयमूर्ति त्रिकालज्ञा त्रिगुणा शस्त्ररूपिणी शुम्भासुरप्रमथिनी शुभ्रदा च स्वरात्मिका रक्तबीजनिहन्त्री च। चामुण्डा चाम्बिका तथा मुण्डकाय प्रहरणा धूम्रलोचनमर्दना सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता कालरात्रिकलाधारा रूपसौभाग्यदायिनी वाग्देवी च वरारोहा वाराही वारिजासना चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिता कान्ता कामप्रदा वन्ध्या विद्याधरसुपूजिता श्वेतासना नीलभुजा चतुर्वर्गफलप्रदा चतुराननसाम्राज्या रक्तमन्ध्या निरञ्जना हंसासना नीलजङ्घा ब्रह्मविष्णुशिवात्मिका एवं सरस्वती देव्या नाम्नामष्टोत्तरं शतम्। सरस्वती महाभद्रा महामाया वरप्रदा श्रीपदा पद्मनिलया पद्माक्षी पद्मवक्त्रगा शिवानुजा पुस्तकभृत ज्ञानमुद्रा रमापरा कामरूपा महाविद्या महापातकनाशिनी महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवंदिता महाकाली महापासा महाकारा महांगुसा पिता च विमला विश्वा विद्युन्माला च वैष्णवी चंद्रिका चंद्रवदना चंदलेखा विभूषिता सावित्री सुरसा देवी दिव्यालंकारभूषिता वाग्देवी वसुधा तीव्रा महाभद्रा महाबला भोगदा भारती भामा गोविंदा गोमती शिवा जटिला विंध्यवासा च विंध्याचल विराजिता चंडिका वैष्णवी ब्राह्मी ब्रह्मजानैक साधना सौदामिनी सुधामूर्ति सुब्रदा सुरपूजिता सुवासिनी सुनासा च विनिद्रा पद्मलोचना विद्यारूपा विशालाक्षी ब्रह्मजाया महाफला त्रैमूर्ति त्रिकालज्ञा त्रिगुणा शस्त्ररूपिणी शुम्भासुरप्रमथिनी शुभ्रदा च स्वरात्मिका रक्तबीजनिहन्त्री च चामुण्डा चाम्बिका तथा मुण्डकाय प्रहरणा धूम्रलोचनमर्दना सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता कालरात्रिकलाधारा रूपसौभाग्यदायिनी वाग्देवी च वरारोहा वाराही वारिजासना चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिता कान्ता कामप्रदा वन्ध्या विद्याधरसुपूजिता श्वेतासना नीलभुजा चतुर्वर्गफलप्रदा चतुराननसाम्राज्या रक्तमन्ध्या निरञ्जना हंसासना नीलजङ्घा ब्रह्मविष्णुशिवात्मिका एवं सरस्वती देव्या नाम्नामष्टोत्तरं शतम्।